मुखेन सह भवति चेत् तद् कतिविधं पठनकौशलसन्दर्भात् एव प्रश्नः अस्ति। मुखरतपठनं भवति द्विविधं। यत् सामान्यरूपेण वयं पठनम् इति वदामः तदेव अस्ति मुखरतपठनम्। अन्यथा पठनं तु मुखेन विना तु भवितुमेव न अर्हति। मुखं चक्षुः तु एतयोः मेलनेन एव पठनं भवति। कदाचित् चक्षुं विना अपि पठितुं शक्नुमः, यथा दृष्टिहीनजनाः पठन्ति, किन्तु मुखेन विना तु पठितुं न शक्नुमः। अतः मुखेन सह पठनं कतिविधं? द्विविधं। यद् वयं वदामः सस्वरपठनं पुनश्च मौनवाचनम् अथवा मौनपठनम्। अतः उभयं पठनं भवति, मुखं द्वारा एव भवति। अतः पठनं कतिविधम् इति कुत्रचित् प्रश्नः आगच्छति, कुत्रचित् मुखरतपठनम् इति अपि प्रश्नः भवति। अतः एतद् भवन्तः सर्वे ध्यानेन स्थापयन्तु। मुखरतपठनं द्विविधम्। अग्रिमं प्रश्नं प्रति गच्छामः। आख्यरिकपठनं कस्य अन्तर्भुक्तः भवति? अक्षरेण सह पठनं कस्य पठनस्य अन्तर्भुक्तः भवति? सस्वरपठनं, मौनपठनं, मुखरतपठनं, किमपि न? मुखरतपठनं तु न भवति, यतोहि मुखरतपठने किं भवति, वयं केवलं शब्दान् किं पठनस्य एव द्विविधं भवति, पठनम् एव मुखरतपठनम् इति वक्तुं शक्नुमः। अतः मुखरतपठनं न भवति सामान्यरूपेण, किमपि न भविष्यति, यतोहि मुखरतपठनं न भवति। अतः अग्रे अस्ति सस्वरपठनं, पुनश्च अस्ति मौनपठनम्। अत्र सम्यक् उत्तरं भवति सस्वरपठनम् इति। सम्यक् उत्तरं भवति सस्वरपठनं। सस्वरपठनमपि चतुर्विधं भवति। एकम् अस्ति, किञ्चित् सम्यक् रूपेण अत्र लिखामः, चतुर्विधम् अस्ति। एकम् अस्ति लययुक्तं पठनं भवति, आख्यरिकपठनस्य अन्तर्भुक्तः, क्षम्यतां, सस्वरपठनस्य अन्तर्भुक्तः भवति लययुक्तपठनं। पुनश्च अनन्तरम् अस्ति आख्यरिकपठनम् इति, द्वितीयं वयं वक्तुं शक्नुमः आख्यरिक इति। पुनश्च मौखिकपठनं, मौखिकमपि एकं वर्तते, मौखिकपठनम् अपि। अन्ते पुनः अस्ति गृहपठनम् इति। अतः सस्वरपठनमपि चतुर्विधम्। एकमस्ति लययुक्त, पुनः अस्ति आख्यरिक, गृहपठन, मौखिकपठन, एवं प्रकारेण सस्वरपठनमपि चतुर्षु भागेषु विभक्तः भवति। भवन्तः कियत् अङ्कान् भवतः आगच्छति तदपि भवन्तः कामेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। अन्तिमकाले एव लिखन्तु, निम्नोक्तेषु कः मौनपठनस्य अन्तर्भुक्तः? अधोभागे ये चत्वारः विकल्पाः सन्ति तेषु कः मौनपठनस्य अन्तर्भुक्तः अस्ति? यन्त्रवत् पठनम्, अवघोषपठनम्, एबि च किमपि न। सम्यक् उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। प्रायतः इदानीं पर्यन्तं केवलं पठनसन्दर्भात् एव प्रश्नाः सन्ति, पठनकौशलसन्दर्भात् एव। मौनपठनस्य अन्तर्भुक्तः भवति यन्त्रवत् पठनम्, अवघोषपठनं। घोषम् अर्थात् उच्चि रटनम्। अतः अत्र सम्यक् उत्तरं भवति ए बि च। अग्रे पश्यामः अग्रिमं प्रश्नं प्रति। स्वकीयसृजनात्मकज्ञानं भाषया परिप्रकाशनं का विधिः भवति? अर्थात सृजनात्मक अर्थात रचनात्मक। अस्माकं सविधि यद् ज्ञानम् अस्ति तदेव ज्ञानं यदि वयं भाषाद्वारा परिप्रकाशनं कुर्मः तर्हि सा का विधिः भवति? चत्वारः विकल्पाः सन्ति। श्रुतलेखः, पुनः अनुलेखः, प्रतिलेखः, पुनश्च निबन्धलेखः। लेखनसन्दर्भात् एव अयं प्रश्नः अस्ति। मुख्यतः वयमपि जानीमः, सर्वे जानन्ति, लेखनकौशलम् अथवा लेखः चतुर्विधः भवन्ति। यथा अस्ति अनुलेखः, प्रतिलेखः, श्रुतलेखः। तत्र इतोपि एकः कश्चन अंशः अपि योजितः कुत्रचित् भवति, केषुचित् पुस्तकेषु भवति, तद् भवति निबन्धलेखः। निबन्धलेखः इत्युक्ते तद् वयं यत्किमपि अस्माकं चिन्तने अस्ति तस्य यदा परिप्रकाशनं भवति तदेव भवति निबन्धलेखः। यथा बाल्यकाले अपि वयं निबन्धाः लिखितवन्तः, किन्तु इदानीं तद् विश्वविद्यालयस्तरे भवति, सेमिनार् वत् एव भवति। सेमिनार् मध्ये वयं यत् किमपि उपस्थापयामः तदेव भवति लेखवत् एव। अतः अत्र सम्यक् उत्तरं भवति अस्माकं चिन्तनं यद् अस्ति तत् कुत्र प्रकाशनं भवति? निबन्धलेखमध्ये। यतोहि श्रुतलेखः श्रुत्वा लिखामः, अत्र शिक्षकः यद् वदति तदेव वयं लिखामः, अत्र अस्माकं सृजनात्मकशक्तेः विकासः न भवति। पुनश्च अनुलेखः अनुकरणं कृत्वा लेखनं भवति। तत्र कृष्णफलके भवतु अथवा पुस्तिकायां यत् किमपि अस्ति तत् अनुकरणं लेखनं भवति, अतः अनुलेखः अपि न भवति। प्रतिलेखः कृष्णफलके अथवा
पुस्तिकायाम् अस्माकं शिक्षकः यत् किमपि तस्य अनुगुणं तस्य अधः तथैव वयं लिखामः, अतः एषः भवति प्रतिलेखः। अतः अत्र सम्यक् उत्तरं भवति निबन्धलेखः इति। अग्रिमं प्रश्नं प्रति गच्छामः। राजा लक्ष्मणसेनस्य सभारत्नः कः आसीत्? अत्यन्तं महत्त्वपूर्णः प्रश्नः वर्तते। संस्कृतकवीनां सन्दर्भात् एव अयं प्रश्नः अस्ति। राजा लक्ष्मणसेनस्य सभारत्नः कः आसीत्? राजा लक्ष्मणसेनस्य सभारत्नः आसीत् जयदेवः। भवन्तः अपि एतस्य उत्तरं जानन्ति इति चिन्तयामि। अग्रिमं विकल्पं प्रति गच्छामः। संस्कृतभाषायाः प्राणतत्त्वम् अस्ति अनुवादः सन्धि व्याकरणं समासः। किञ्चित् अत्र स्पष्टतां करोमि। जयदेवस्य एका कृतिः अपि अस्ति, तदेव भवति गीतागोविन्दः इति। कदाचित् परीक्षासु प्रश्नः भवितुम् अर्हति। संस्कृतभाषायाः प्राणतत्त्वम् अस्ति अनुवादः सन्धि व्याकरणं समासः। अर्थात् भाषायाः प्राणं कः इति अत्र प्रश्नः अस्ति सामान्यरूपेण। अत्रापि भवन्तः द्रष्टुम् अर्हन्ति। सम्यक् उत्तरम् अत्र भवति व्याकरणम् इति। सम्यक् उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु एव। यतोहि सन्धि समासद्वयमेव व्याकरणस्य एव अंशाः सन्ति। वयं सर्वे जानीमः व्याकरणस्य अंशः एव भवन्ति सन्धि एवं समासः च। पुनश्च अनुवादः अपि व्याकरणस्य अंशः अस्ति। अतः सम्यक् उत्तरं किं भवति? भाषायाः प्राणतत्त्वम् एव भवति व्याकरणं। व्याकरणेन विना भाषा कदापि शुद्धा न भवति। एवमपि प्रश्नः भवितुम् अर्हति। वेदाङ्गपुरुषे वेदाङ्गपुरुषस्य मुखं किम्, अथवा व्याकरणं डे स्मृतम्, एवं प्रकारेण अपि प्रश्नाः भवितुम् अर्हन्ति। अतः व्याकरणं वेदाङ्गपुरुषस्य मुखम् इति वयं वक्तुं शक्नुमः। अग्रिमः प्रश्नः अस्ति। भाषा प्रयोजनम् अस्ति। भाषा किमर्थम् आवश्यकं? प्रयोजनम् अर्थात् आवश्यकं भवति। भावग्रहणं, विज्ञान अभिवर्धनं, व्यवहारज्ञानसम्पादनम्, उपरोक्त सर्वम्। अत्यन्तः सरलः प्रश्नः एव। इतः अपि एतस्मात् प्रश्नात् अपि सरलः प्रश्नः अपि नास्ति। भाषा किमर्थम् आवश्यकं? न भावग्रहणाय अपि भाषा आवश्यकं। भावग्रहणम् अर्थात् कस्यचित् चिन्तनं ग्रहणाय किं भाषा आवश्यकी। विज्ञानस्य ज्ञान अर्थात् ज्ञानवर्धनाय अपि भाषा आवश्यकी अस्ति। या कापि भाषा भवतु, केवलं संस्कृतविषये अत्र अहं न वदामि। व्यवहारज्ञानसम्पादनं, व्यवहारकुशलताम् अकुशलतां प्राप्तुमपि भाषायाः आवश्यकता अस्ति। अतः अत्र समुचितविकल्पः भवति उपरोक्त सर्वम् इति। अग्रिमं प्रश्नं प्रति गच्छामः। नाटकपाठ्ययोजनां शिक्षकः रङ्गमञ्चे कारयति। नाटकपाठ्ययोजनां यदा चालयति शिक्षकः, तदा शिक्षकः रङ्गमञ्चे किं करोति? पाठनं करोति, अभिनयं करोति, लेखनं करोति, वाचनं करोति। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये अपि दातुं शक्नुवन्ति। नाटकमस्ति, नाटकः अस्ति, अतः नाटकनिमित्तमपि कदापि शिक्षकः पाठनस्य अभ्यासं न कारयिष्यति, लेखनमपि तथा न कारयिष्यति, वाचनमपि न कारयिष्यति। अतः अत्र सम्यक् विकल्पः भवति अभिनयम् इति। सम्यक् विकल्पः अत्र अस्ति अभिनयम्। अभिनयं द्वारा एव शिक्षकः नाटकस्य अधिकाधिकप्रयासम् अथवा अधिकाधिकप्रयोगः पाठ्ययोजनाक्षेत्रे अथवा भवतु अथवा शिक्षणक्षेत्रे एव करोति। अग्रिमः प्रश्नः अस्ति। अभिज्ञानशाकुन्तलं किम् अस्ति? सर्वे जानीमः अभिज्ञानशाकुन्तलम् अत्यन्तः सरलः प्रश्नः एव अस्ति। महर्षि तु नास्ति, महाकवि कालिदासस्य एव कृतिः भवति, नाम प्रतिष्ठाकृतिः इति वक्तुं शक्नुमः। अभिज्ञानशाकुन्तलमेव। अतः अभिज्ञानशाकुन्तलम् एकं नाटकं भवति। महाकाव्यं नास्ति, खण्डकाव्यं नास्ति, कथा नास्ति। अत्र समुचितविकल्पः भवति नाटकम् इति। कालिदाससन्दर्भे पुनश्च भाषासन्दर्भे स्वतन्त्र वीडियो द्वयम् अहं निर्मितवान्। वीडियो भवन्तः ऐ बटन् मध्ये अस्ति, द्रष्टुम् अर्हन्ति। यतोहि कालिदाससन्दर्भे अद्य एव अहं वीडियो अप्लोड् कृतवान्। प्रत्येकस्य नाटकविषये अपि तत्र किञ्चित् सामान्यरूपेण अपि अहं स्पष्टतामपि दत्तवान्। अतः भवन्तः तद् कालिदासस्य जीवनीचरित्रं पुनश्च तस्य कृतिविषये अवश्यं पश्यन्तु इति निवेदनमस्ति। अग्रिमं प्रश्नं प्रति गच्छामः। निम्नोक्तेषु शब्देषु उपसर्गरहितः शब्दः अस्ति। निम्नोक्ते ये शब्दाः सन्ति अनुरागः, परागः, विरागः, संलापः, एतेषु कुत्र प्रयोगः नास्ति उपसर्गस्य इति। उपसर्गाणां विषये किञ्चित् वदामि। प्र, पर, अप, सम, अनु, अब, निस्, निर्, दुस्, दुर्, बि, आङ्, अधि अपि एवं प्रकारेण 22 उपसर्गाः अस्माकं संस्कृतसाहित्ये व्याकरणे एव वर्तन्ते। अतः अधस्तने कः कुत्र किं नास्ति? उपसर्गः नास्ति। किञ्चित् विच्छेदं कुर्मः। प्रारम्भिकसमये शब्दं पश्यन्तु। रागः इति शब्दः अस्ति सर्वत्र। रागः, विरागः, संलापः। अतः अत्र उपसर्गाणां वयं चयनं कुर्मः। प्रारम्भिकसमये अनु उपसर्गः अस्ति,
रागः भवति चेत् उपसर्गः प इति उपसर्गः एव नास्ति। विरागः बीङ् उपसर्गः अस्ति एव। पुनश्च संलापः सम् उपसर्गः अस्ति एव। अतः अत्र सम्यक् उत्तरं भवति परागः इति। पराग इति अत्र किम् उपसर्गः एव नास्ति। एतस्मात् उपसर्गसन्दर्भात् प्रश्नः एवं प्रकारेण आगच्छन्ति। अतः उपसर्गसन्दर्भं भवन्तः किञ्चित् नाम सम्यक् रूपेण पश्यन्तु इति निवेदनमस्ति। अग्रिमप्रश्नः अस्ति, संस्कृतशिक्षणे प्राचीनपद्धतेः मुख्य उद्देश्यम् अस्ति। प्राचीनपद्धत्यां मुख्य उद्देश्यं किम् आसीत्? भारतीयसंस्कृतेः परिचयः, स्वाध्यायं प्रति छात्राणाम् अभिरुचि उत्पादनं, शुद्ध उच्चारणस्य सामर्थ्यप्रदानं, सर्वमपि। अर्थात संस्कृतशिक्षणे प्राचीनपद्धतेः उद्देश्यं किम् अस्ति? भारतीयसंस्कृतेः परिचयप्रदानम् आवश्यकमस्ति। अन्यथा संस्कृतिं विना संस्कृतं नास्ति, संस्कृतं विना अपि संस्कृतिं नास्ति। अतः भारतीयसंस्कृतिविषये परिचयप्रदानम् अत्यन्त आवश्यकमस्ति। स्वाध्यायं प्रति छात्राणाम् अभिरुचि उत्पादनम् अर्थात छात्राः कथं स्वयं पठिष्यन्ति तदर्थम् अपि रुचि उत्पादनम् आवश्यकमस्ति। शुद्ध उच्चारणस्य सामर्थ्यप्रदानं, यथा ते शुद्धरूपेण वदिष्यन्ति तदर्थमपि अस्माकं प्रयासं भवेत्। अतः अत्र समुचितविकल्पः भवति सर्वमपि। ऑप्शन डी एव अत्र सम्यक् उत्तरं भवति। अग्रिमप्रश्नः, अनुवादशिक्षणस्य उद्देश्यम् अस्ति। वयं किमर्थम् अनुवादं पाठयामः? छात्रेषु संस्कृतलेखनस्य योग्यता उत्पादनं, छात्राणां शब्दभण्डारस्य अभिवर्धनं, शब्दकोशस्य वृद्धिः भवति। अनुवादपाठनस्य किं लक्ष्यम् अस्ति इति प्रश्नः अस्ति। अनुवादसन्दर्भे एव प्रारम्भिकसमये अनुवादशिक्षणपद्धतिविषये भवन्तः ज्ञातुम् अर्हन्ति। भण्डारकरपद्धतिः अथवा अनुवादशिक्षणपद्धतिः इति स्वतन्त्र वीडियो अस्ति, आई बटन् मध्ये द्रष्टुम् अर्हन्ति। अन्यथा प्लेलिस्ट् मध्ये कॉन्ट्रैक्ट टीचर पेपर 2 इति अस्ति स्वतन्त्र प्लेलिस्ट्, तत्रापि गत्वा द्रष्टुम् अर्हन्ति। अनुवादशिक्षणस्य उद्देश्यं किम् अस्ति? अनुवादशिक्षणस्य उद्देश्यं भवति संस्कृतलेखनस्य योग्यता उत्पादनं, शब्दभण्डारस्य अपि ज्ञानवर्धनम् अथवा अभिवर्धनं, शब्दकोशस्य अपि वृद्धिः। एते त्रयः एव अनुवादशिक्षणस्य उद्देश्यं भवति। अतः सम्यक् विकल्पः भवति सर्वमपि इति। अग्रिमं प्रश्नं प्रति गच्छामः। कः प्रयोगः शुद्धः? अयं प्रश्नः व्याकरणसन्दर्भात् एव अस्ति। सर्वत्र पश्यन्तु, अलम् इति अव्ययपदमेव अस्ति। अलम् योगे वयं सर्वे जानीमः तृतीयविभक्तिः भवति। अथा विवादेन अलम्, क्रोधेन अलम्, एवं प्रकारेण प्रयोगः सर्वत्र भवति। अतः अत्र अस्ति कः प्रयोगः शुद्धः इति। अलम् इति पदं व्यवहारं कृत्वा भवन्तः वक्तुं शक्नुवन्ति। अलम् हसिताय, अलम् इति प्रयोगे तृतीयविभक्तिः भवति। अलम् हसिताय न, यतोहि हसिताय चतुर्थी अस्ति। अलम् हसितेन अत्र तृतीया अस्ति। अलम् हसितः अत्रापि प्रथमा अस्ति। अलम् हसितस्य अत्र षष्ठी अस्ति। अतः सम्यक् विकल्पः भवति अत्र द्वितीयविकल्पः एव, अलम् हसितेन। अग्रे अस्ति बाह्यप्रयत्नाः सन्ति। कति बाह्यप्रयत्नाः सन्ति? सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। बाह्यप्रयत्नाः 11 बाह्यप्रयत्नाः सन्ति। अग्रिमं प्रश्नं प्रति गच्छामः। निबन्धात्मकपरीक्षा अपेक्षया का परीक्षा विश्वसनीया भवति? पूर्वमेव अहं गतदिनमपि एतत् प्रश्नं पृष्टवान्। अतः उत्तरं ये जानन्ति अत्र कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। निबन्धात्मकपरीक्षा अपेक्षया का परीक्षा विश्वसनीया भवति? साक्षात्कारपरीक्षा, मौखिकपरीक्षा, वस्तुनिष्ठपरीक्षा, लिखितपरीक्षा। किञ्चित् स्पष्टतां करोमि। परीक्षासन्दर्भे अपि वीडियो निर्मितवान्। बहूनां निवेदनम् आसीत् परीक्षा पुनश्च परीक्षणं मूल्याङ्कनसन्दर्भे वीडियो करोतु इति। अतः उभयो वीडियो परीक्षण सन्दर्भे पुनश्च मूल्याङ्कनसन्दर्भे वीडियो उपलब्धः अस्ति आई बटन् मध्ये, द्रष्टुम् अर्हन्ति। निबन्धात्मकपरीक्षा अपेक्षया वस्तुनिष्ठपरीक्षा किं भवति? अत्यन्त विश्वासयोग्या भवति। परीक्षा भवति मूलतः द्विविधम्। एकमस्ति निबन्धः किं लिखितपरीक्षा, अन्यमेकमस्ति मौखिकपरीक्षा। तत्र लिखितपरीक्षा अपि द्विविधा अस्ति। एका अस्ति निबन्धात्मकपरीक्षा, पुनश्च अन्य एका अस्ति वस्तुनिष्ठपरीक्षा। निबन्धात्मकपरीक्षायाः के गुणाः सन्ति, के दोषाः सन्ति, पुनश्च वस्तुनिष्ठपरीक्षायां के गुणाः सन्ति, के दोषाः सन्ति, एतेषु विषयेषु पूर्वमेव अहं चर्चां कृतवान्। तत्र भवन्तः द्रष्टुम् अर्हन्ति। अतः निबन्धपरीक्षा अपेक्षया वस्तुनिष्ठपरीक्षा अत्यन्त विश्वासयोग्या भवति। तदर्थमेव अस्माकं OSSTT भवतु, OTET भवतु, CTET भवतु, सर्वत्र एव निबन्धात्मक अपेक्षया का परीक्षा भवति इत्युक्ते वस्तुनिष्ठपरीक्षा एव चलति। अष्टाध्यायी इति पाणिनीयग्रन्थे अध्यायाः सन्ति। सरलः प्रश्नः। एतस्मात् प्रश्नात् इतोपि सरलः प्रश्नः अन्यत्रापि नास्ति। अष्टाध्यायी इत्युक्ते वयं ज्ञातुं पारयामः। अष्टाध्यायी इत्युक्ते
अष्टानम् अध्यायानां समाहारः। कुत्र अस्ति तर्हि अध्यायः कति भवति? 8 एव। हाँ, प्रश्न एवं प्रकारेण कदाचित् भवितुम् अर्हति। अष्टाध्यायीग्रन्थस्य प्रणेता कः? पाणिनि। पुनश्च अस्ति अष्टाध्यायी इति ग्रन्थस्य पर्यायवाची नाम अथवा अन्य नाम किम् अस्ति? तत्र वयं लिखितुं पारयामः सपादसप्त इति लिखितुं शक्नुमः। सपादसप्तशती इति अस्ति, यतोहि तत्र प्रायोगिकदृष्ट्या अपि सार्ध सप्त अध्यायाः प्रायोगिकदृष्ट्या उपयुक्ताः सन्ति, अतः तस्य पर्यायवाची नाम भवति। किन्तु प्रायतः सर्वत्र अष्टाध्यायी प्रश्नः आगच्छति। अग्रिमः प्रश्नः अस्ति व्याकरणसन्दर्भात् एव। यकारस्य उच्चारणस्थानं किम्? वयं सर्वे जानीमः यकारस्य उच्चारणस्थानं किं भवति? तालु, कण्ठोष्ठ, ओष्ठ, मूर्धा। उच्चारणस्थानं प्रथमसूत्रं भवति अकुह विसर्जनीयानां कण्ठः, अतः कण्ठो न भवितुं न अर्हति। अनन्तरम् आगच्छति द्वितीयं सूत्रं युचुयशाणां तालु, अतः अत्र सम्यक् उत्तरं भवितुं किम् अर्हति? तालु। तालु एव अत्र सम्यक् उत्तरं। यत्र तालुतः के उच्चारणं भवति? इ हर्षै दीर्घै पुनः च वर्ग, यत्र च छ ज झ न्य आगच्छति, पुनश्च य, अतः यवर्णस्य उच्चारणस्थानम् अस्ति तालु एव। इचुयशानां तालु इति सूत्रानुसारेण। संस्कृतशिक्षणे किं श्रव्यसाधनम् उपयोगी नास्ति? एतेषु अधलिखितेषु कः संस्कृतशिक्षणे श्रव्यसाधन उपयोगी नास्ति, अर्थात् श्रव्य उपयुक्तम् एव नास्ति? आकाशवाणी, मानचित्रं, ग्रामोफोन्, टेप् रेकार्डर्। द्रष्टुमर्हन्ति एव अत्र अत्यन्तः सरलः प्रश्नः। अत्र ये केऽपि प्रश्नाः सन्ति तत्र आकाशवाणी एव श्रव्य उपकरणं, ग्रामोफोन् श्रव्य उपकरणं, टेप् रेकार्डर् अपि श्रव्य उपकरणं, किन्तु मानचित्रं केवलं दृश्य उपकरणम् अस्ति, अतः अत्र सम्यक् विकल्पः भवति मानचित्रम् इति। अग्रिमः प्रश्नः शिक्षण अध्यापकस्य अभिन्नः मित्रम् अस्ति। शिक्षणक्षेत्रे शिक्षकस्य मित्रं कः अस्ति इति प्रश्नः अस्ति। मित्रसन्दर्भात् बहु प्रश्नाः आगच्छन्ति। विद्यालयस्य प्राणभूतः कः? विद्यालयस्य प्राणभूतः भवति कक्षा भवति, कुत्रचित् विद्यार्थी अपि दर्शयन्ति। तथैव अत्र प्रश्नः अस्ति शिक्षणे अध्यापकस्य अभिन्नं मित्रं कः अस्ति? श्यामपट्टः, चार्ट्, चित्रं, मानचित्रम्। अत्यन्तः सरलः प्रश्नः एव, उत्तरं वक्तुं वयं पारयामः। शिक्षणे अध्यापकस्य अभिन्नं मित्रं भवति श्यामपट्टः इति। यतोहि श्यामपट्टेन विना कदापि कुत्रापि सा प्राचीनकालः भवतु अथवा इदानीन्तनकालः भवतु, सर्वत्र श्यामपट्टस्य प्रयोगः भवति एव। हाँ, इदानीम् आधुनिककाले चार्ट् इत्यादीनां मानचित्राणां चित्राणां प्रयोगं भवति, किन्तु प्राचीनकालात् आरभ्य इदानीं पर्यन्तं सर्वत्र श्यामपट्टस्य प्रयोगः भवति एव। सम्यक् उत्तरम् अत्र भवति श्यामपट्टः इति। अग्रिमः प्रश्नः भाषाशिक्षणस्य महत्त्वपूर्णविशेषता अस्ति। वयं किमर्थं भाषां पाठयामः? व्याकरणस्य ज्ञानवर्धनाय, व्यवहारज्ञानं प्राप्तुं, शुद्ध उच्चारणाय, विद्यार्थिनां रुचिः अस्ति तदर्थं। सरलः प्रश्नः एव अस्ति। भाषाशिक्षणस्य महत्त्वपूर्णविशेषता भवति शुद्ध उच्चारणं। शुद्ध उच्चारणाय एव वयं भाषां पाठयामः। भाषाशिक्षणस्य लक्ष्यमस्ति अस्माकं शुद्ध उच्चारणम् इति। अग्रिमं प्रश्नं संस्कृतशिक्षणं भवतु। प्रश्न एवं यदि भवति चेत् कदाचित् वयं लिखितुं पारयामः। ये व्याकरणज्ञानम् इति वदन्ति तेषां कृते वदामि। शब्दानाम् उत्पत्ति, सृष्टि, शुद्धता इत्यादि विषये कुत्र लिखितमस्ति तत्र लिखितुं पारयामः व्याकरणज्ञानं, किन्तु अन्यथा भाषाशिक्षणस्य महत्त्वपूर्णम् उद्देश्यं भवति शुद्ध उच्चारणमेव। अग्रिमः प्रश्नः अस्ति लिखितपरीक्षायां प्रश्नाः सन्ति, पुनश्च परीक्षणसन्दर्भात् ये प्रश्नाः सन्ति। लिखितपरीक्षायां ये प्रश्नाः सन्ति ते कीदृशाः प्रश्नाः वर्तन्ते? निबन्धात्मक, लघु उत्तरात्मक, वस्तुनिष्ठप्रश्नाः सर्वे। परीक्षणसन्दर्भे ये अस्माकं वीडियो दृष्टवन्तः ते एतस्य उत्तरं दातुम् अर्हन्ति। अत्यन्तः सरलः प्रश्नः एव अस्ति। सर्वे प्रश्नाः एव भवन्ति। लिखितनिबन्धपरीक्षायां ये प्रश्नाः सन्ति ते निबन्धात्मकः भवन्ति। लाङ्ग् टाइप् ऑफ क्वेश्चन यद् वयं वदामः लाङ्ग् टाइप् ऑफ क्वेश्चन भवति। लघु उत्तरात्मक शॉर्ट टाइप ऑफ, पुनश्च वस्तुनिष्ठप्रश्नाः भवन्ति। तत्रापि एकेन पदेन उत्तरं ददातु अथवा शुद्धम् अशुद्धं चिन्तयतु, एतत् सर्वं भवति एव वस्तुनिष्ठप्रश्नाः। पुनश्च अन्ते अस्ति सर्वे इति। अतः एते सर्वे एव लिखितनिबन्धपरीक्षायाः अन्तर्भुक्ताः भवन्ति। लिखितनिबन्धपरीक्षा अपि द्विविधं भवति। निबन्धात्मक परीक्षा, तत्रापि पुनः भवति लिखितनिबन्धः नास्ति, एतत् भवति परीक्षा। परीक्षा द्विविधा भवति। एका अस्ति लिखितनिबन्धपरीक्षा, अन्या एका अस्ति वस्तुनिष्ठपरीक्षा। क्षम्यतां, मौखिकपरीक्षा, लिखितपरीक्षा। लिखितपरीक्षा द्विविधा भवति, वस्तुनिष्ठपरीक्षा, निबन्धात्मकपरीक्षा। अस्तु,
अग्रे गच्छामः। निम्नोक्तेषु अनुवादस्य प्रकारः अस्ति। अधो ये सन्ति तेषु अनुवादस्य कः प्रकारः क्षम्यतां नास्ति। चित्रानुवाद, अक्षरश अनुवाद, तथ्यानुवाद, छायानुवाद। अत्र सम्यक् समुचितविकल्पं ये जानन्ति ते कमेण्ट् बाक्स् मध्ये लेखितुम् अर्हन्ति। निम्नोक्तेषु अनुवादस्य प्रकारः न भवति चित्रानुवाद। यतोहि अक्षरस्य अनुवादः तु भवति एव, अक्षरं दृष्ट्वा एव वयं कुर्मः अक्षरस्य अनुवादः। तथ्यानुवाद, तथ्यं केवलं स्वीकुर्मः, तथ्यम् आधारीकृत्य वयम् अनुवादं कुर्मः। यथा किमपि आर्टिकल् प्रकाशनं भवति तद् आधारीकृत्य एव प्रश्नानाम् उत्तरम् आगच्छन्ति, तद् आधारीकृत्य एव प्रकाशनम् एकं रिपोर्ट् भवति, ततः भवति तथ्यानुवाद। छायानुवाद, छायानुवाद अर्थात् भाषानुवादः भवति, छायानुवाद समानरूपमेव भवति। अर्थात् यत् लिखितम् अस्ति उत्कलभाषया तदेव नाम जन्मभूमि इति प्रबन्धः उत्कलभाषया लिखितम् अस्ति, तस्य छायानुवादः भवति। अर्थात् तत्र यत् पदमस्ति तदेव पदं वयं यदि प्रकाशनं कुर्मः तदेव भवति छायानुवाद। तथ्यानुवाद अथवा भावानुवाद एवम् अपि भवति। भावानुवादमध्ये भावं तत्र पश्यामः, यथा संस्कृतस्य मेघदूतम् इति काव्यं दृष्ट्वा उत्कले अपि भवन्तः द्रष्टुम् अर्हन्ति। एकः काव्यमस्ति, काव्यं नास्ति प्रबन्धः अस्ति, पुष्पपुरवर्ष आवरण इति। ये +2 मध्ये पठन्ति तेषां कृते अयं विषयः अस्ति। सम्पूर्णरूपेण भावं दृष्ट्वा एव कालिदासस्य भावं दृष्ट्वा अत्र प्राबन्धिकः एवं प्रबन्धं रचनां करोति, यस्य नाम अस्ति पुष्पपुरवर्ष आवरण इति। अतः अत्र सम्यक् उत्तरं भवति चित्रानुवाद। चित्रानुवाद अनुवादशिक्षणस्य एव अंशः एव न भवति। अग्रिमं प्रश्नं प्रति गच्छामः। शिक्षणम् अस्माकं भवेत्, अस्माकं शिक्षणं कीदृशं भवेत्? संश्लेषणात् विश्लेषणं प्रति गच्छेत्, कठिनात् कठिनं प्रति कदापि न, सरलात् कठिनं प्रति अथवा तर्कात् मनोविज्ञानं प्रति। अत्र सम्यक् उत्तरं भवति सरलात् कठिनं प्रति अस्माकं शिक्षणं सर्वदा गच्छेत्। उदाहरणतः प्राक्टिकल् अर्थात् प्रयोगं प्रति गच्छेत्। अतः अत्र सम्यक् उत्तरं भवति सरलात् कठिनं प्रति। शिक्षणं सर्वदा सरलात् कठिनं प्रति एव गच्छेत्। स्वप्नवासवत्ततस्य दाहुक अभूत् न पावकः। एवं नाटकं स्वप्नवासवदत्तस्य इति नाटकात् एव प्रश्नः अस्ति। स्वप्नवासवदत्तस् इति नाटकस्य रचयिता भवति भासः। भासस्य श्रेष्ठकृतिः एव अयं वर्तते। भासस्य अपि 13 नाटकानि अपि इदानीं समुपलब्धाः सन्ति। भासस्य सन्दर्भे अपि अहं स्वतन्त्र वीडियो कृतवान्, तदेव भवन्तः ऐ बटन् मध्ये लिङ्क् अस्ति, तत्रापि गत्वा द्रष्टुम् अर्हन्ति। अत्र दाहक अभूत् न पावकः। अग्रिमः प्रश्नः अस्ति त्रिविक्रमभट्टस्य कृतिः अस्ति। त्रिविक्रमभट्टः एव अस्ति, तस्य का कृतिः अस्ति? त्रिविक्रमभट्टस्य कृतिः भवति नळचम्पू। नळचम्पू त्रिविक्रमभट्टस्य कृतिः वर्तते। अग्रिमः प्रश्नः उरुभङ्गः रचितम्। उरुभङ्ग इति काव्यं केन रचितं? नाटकं, क्षम्यताम्, उरुभङ्ग एकं नाटकं भवति। उरुभङ्गनाटकस्य रचयिता कः? उरुभङ्गनाटकस्य रचयिता भवति भासः एव। पूर्वमपि उक्तवान्, पुनः वदामि, यदि भासस्य सन्दर्भे भवन्तः यदि न पठितवन्तः, यतोहि भाषासन्दर्भात् अवश्यं प्रश्नद्वयमेव समागच्छति परीक्षायाम्। अतः भवन्तः अवश्यं भाषासन्दर्भं भागम् ऐ बटन् प्रति गत्वा तत्र पठितुम् अर्हन्ति। उरुभङ्ग इति नाटकस्य रचयिता भवति भासः। भासः एव उरुभङ्गनाटकस्य रचनां कृतवान्। यत्र अत्र नायकः भवति भीमसेनः। भीमसेनः किं करोति? उरुभङ्ग अर्थात् दुर्योधनस्य उरु अर्थात् यत् वयम् उत्कलभाषा अन्टा इति वदामः, तस्य अधोभागे एव प्रहारं करोति, जङ्घ इति वदामः, तत्र प्रहारं करोति, तद् भग्नं भवति, अनन्तरं दुर्योधनं मृत्युवरणं करोति। अतः अत्र नायकः भवति भीमसेनः। पुनश्च कस्य विषये वर्णितः अस्ति? दुर्योधनविषये। दुर्योधनविषये अत्र वर्णितः अस्ति। अतः एतदेव आसीत् भाषस्य सन्दर्भे एव अयं प्रश्नः। अग्रिमं प्रश्नं प्रति गच्छामः। चतुर्नपुंसकलिङ्गे प्रथमायां चतुर्शब्दः अस्ति, वयं जानीमः एव। चतुर्शब्दस्य संख्यावाचकशब्दः भवति चतुर् इति। चतुर् इति शब्दस्य प्रथमविभक्त्यां किं भवति? चत्वारि, चत्वारः, चतस्रः, चतुर्णां। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। प्रायः एतादृशः प्रश्नाः तु व्याकरणसम्बन्धीयप्रश्नाः परीक्षासु भवन्ति एव। चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमायां भवति चत्वारि। किञ्चित् पुनः स्पष्टं करोमि। एकः, एकः, एका, पुनश्च एकम्, एतद् भवति एका। पुनः अनन्तरमस्ति एकं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे। द्वितीयविभक्त्यां किं भवति?
द्वे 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 इति भवति केवलं द्वे इति सर्वत्र पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे द्वे एव आगच्छति। तृतीयविभक्त्यां सामान्य परिवर्तनं भवति, तत्र तृतीयविभक्त्यां भवति त्रयः, स्त्रीलिङ्गे भवति तिस्रः, अनन्तरं नपुंसकलिङ्गे अस्ति त्रीणि इति भवति, नपुंसकलिङ्गे त्रीणि भवति। कदाचित् यदि प्रश्नः भवति चेत् एतस्मात् सन्दर्भात् प्रश्नः भवितुम् अर्हन्ति। त्रीणि मध्ये सामान्यत्र भवति त्रीणि इति दीर्घैकारः एव आगच्छति अत्र। अस्तु, अनन्तरम् अस्ति चत्वारः, चत्वारः मध्ये अत्र लिखितम् अस्ति चत्वारः पुल्लिङ्गे भवति, स्त्रीलिङ्गे चतस्रः, नपुंसकलिङ्गे चत्वारि भवति, अतः अत्र सम्यक् उत्तरं भवति चत्वारि इति। अग्रिमं प्रश्नं प्रति गच्छामः। ऊर्ध्व एतत् अभवत् एव, एतदपि अभवत्। क्रियान्वयी किं? क्रियान्वयी कारकं। क्रियान्वयी समासः न भवति, वाक्यं न भवति, पदं न भवति, अतः सम्यक् उत्तरं भवति कारकं। समानप्रश्नः अपि आसीत् एव 2021 OSSTT परीक्षायां क्रियान्वयी कारकम्, अर्थात् कारकं किं करोति? क्रियाम् अर्थम् एव प्रकाशयति, क्रियया अर्थं प्रकाशयति, अतः क्रियान्वयी कारकम् इति वक्तुं शक्नुमः। अग्रिमप्रश्नः, गायकः शब्दस्य स्त्रीप्रत्ययरूपं किं भवति? स्त्रीप्रत्ययसन्दर्भात् वीडियो प्रश्नः अस्ति, स्त्रीप्रत्ययसन्दर्भे अपि अहं वीडियो कृतवान्। यदि भवन्तः न दृष्टवन्तः ऐ बटन् मध्ये अस्ति लिङ्क्, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति। गायकशब्दस्य स्त्रीप्रत्ययः किं भवति? गायकाः, गायकं, गायिका, गायिकाः। समानरूपः प्रश्नः अपि आसीत् 2021 मध्ये। पाचकशब्दस्य स्त्रीरूपं किम् इति एव प्रश्नः आसीत्। अत्र अस्ति गायकशब्दस्य स्त्रीप्रत्ययं किम् अस्ति इति। गायकाः, प्रथमः प्रश्नः अस्ति गायकाः, गायकं, गायिका, गायिकाः। सम्यक् उत्तरं ये जानन्ति ते कमेण्ट् बाक्स् मध्ये उत्तराणि स्थापयितुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति गायिका इति। यतोहि गायकाः बहुवचनस्य एव उदाहरणम् अत्र अस्ति। गायकशब्दस्य बहुवचनं गायकः अस्ति, गायकं द्वितीयविभक्तिः अस्ति, गायिकाः स्त्रीलिङ्गस्य एव बहुवचनम् अस्ति, अतः सम्यक् उत्तरं भवति गायिका इति। अग्रिमं प्रश्नं प्रति गच्छामः। उच्चैपाठः करणीयः, निषिद्धः, प्रशस्तः, शोभनीयः। पठनसन्दर्भात् एव अयं प्रश्नः अपि वर्तते। प्रश्नः अस्ति उच्चैपाठः, उच्चैपाठः करणीयः अथवा न करणीयः। पठनसन्दर्भे वयं सामान्यरूपेण यदा पठितवन्तः तत्रापि आसीत् उच्चैपाठः न करणीयः, मौनपाठः करणीयः। किमर्थम् इत्युक्ते मौनपाठेन विषयान् वयम् अधिकसमयपर्यन्तं स्वस्य स्मरणशक्तिं संस्थापयितुं शक्नुमः। अतः उच्चैपाठः निषिद्धः, निषेधार्थः न करणीयः। अतः एते एव प्रश्नाः केचन आसन्, ये खलु अत्यन्तपरीक्षोपयोगिनः आसीन्, पुनश्च प्रश्नाः अपि बहु विकल्पितः आसीन्। केचन सरलाः आसन्, केचन कठिनाः आसन्, पुनश्च व्याकरणसाहित्यसम्बन्धीयप्रश्नाः अपि आसन्। वयं पुनः मिलामः अग्रिमसत्रे, तत्र इतोपि वयं प्रश्नान् अभ्यासं कुर्मः, तत्र 50 प्रश्नानाम् अभ्यासं कुर्मः। अद्यतनप्रश्नपत्रे भवन्तः कियत् अङ्कान् प्राप्तवन्तः तत् कृपया कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। अस्माकं प्रश्नपत्रं कियत् सम्यक् आसीत् अथवा कियत् छात्रः उपयुक्तः आसीत्, वयमपि अस्माकं प्रश्नपत्रस्य मूल्याङ्कनमपि कर्तुं शक्नुमः। इदानीं विरमामि, पुनः मिलामः अग्रिमसत्रे। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।